सुखकर्ता दुखहर्ता वर्ताभिघ्नाुर्वी पूर्वी प्रेम कृपा जयाची सर्वाङ्गी सुन्दरवटी सेन्दुरा अण्ठी धलके माळमुक्ताफली जय देव जै देव जय देव जय मङ्गलमूर्ति हो श्रीमङ्गलमूर्ति दर्शन मत्रे मन कामनापुरति जयदेव जयदेव तुज गौरी कुमरा चन्दना कुकुमकेशरा -कुम हिरे दलित मुकुट शोभतो बरा ऋणझुणति नूपुरे चरणी गागरिया जयदेव जयदेव जै देव जय देव जय मङ्गलमूर्ति हो श्रीमङ्गलमूर्ति दर्शनमात्रे मनोकामनापूर्ति जयदेव जयदेव लम्बोदर पीताम्बरफणिवरवन्दना वाट्पाहे सदना संकटी पावावे निर्वाणी रक्षावे सुरवरवन्दना जयदेव जयदेव जय देव जय मङ्गलमूर्ति हो श्रीमङ्गलमूर्ति दर्शनमात्रे मन कामनापुरति जयदेव जयदेव घालि पाहिन रूप तुजे प्रेमे आलिङ्गनानन्दे पूजि न भावे वाणि न मणे नमः त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा मनसेन्द्रिये वा बुद्धात्मना वा प्रकृतिस्वभावात् करोमि अध्यक्षक्रन्थपरस्पये नारायणायति समर्पयामि अच्युत केशव रामनायण कृष्णदोदर वासुदेव हरि श्रीधर मधव जानकी जानकीनायक रामचंद्रम भजे हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे सदा सर्वदा योगतुजा गढावा तुझे कारणी देहमादा उपेक्षू नको गुणवन्ता अनन्ता रघुनायका मागणेः आता। उपासनेला भूदेव संताशी सदा सत्कर्म योगे सत्कर्मयोगे वयघालवावे सर्वामुखी बोलवावे कैलास राणा शिवचन्द्रमौळी मणिन्द्रमाता मुकुटिजाली कारुण्यसिन्धु भवदुहारी जवीणशम्भो मदकोण तारी मोरया मोरया मी बालतान्हे तु सेवा करू काय करुकाय जाणे अन्याय माझे कोट्यानुकोटी मोरेश्वरा वा तु पोटी जा जाठिका जाय माझे त्या ठिकाणी त्या निदरूप तुझे मीठे वितो मस्तक जाठिकाणी तेथे तुझे सद्गुरु सद्गुरुपाय दोन्हि अलङ्कापुरी पुण्यभूमी पवित्र इथे नानतो ज्ञानराजा सुपात्र तया आमहापुण्यराशी नमस्कार माझा सद्गुरु ज्ञानेश्वराशि ॐ गण गणपतये नमः अथ मन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन तेऽहं नाकं महिमानः स साध्या सन्ति देवाः ॐ राजादिराजाय प्रसंहे साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भोज्यं स्वा राज्यं वैराज्यम् पारमेष्टं राज्यम् महाराज्यमाधिपत्यमयं समन्तपर्यायीषात् सर्वभौमा सर्वायुषाः आन्तादा परार्थात् पृथ्वी समुद्रपर्यन्ताया एकराळितिः तदप्येषाः श्लोकोः विगितो मरुताः परिवेष्टारोः मरुध्यावसनगृहे अविच्छित्तस्यः कामप्रेरीश्वेदेवासभासदयितिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् श्रीशुभं भवतु ॐ गण् गणपतये नमः समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक like, सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेलायकॉन प्रेस करा धन्यवाद